అందరికీ ఓం నము నారాయణాయ అండి మనం ఇప్పుడు విష్ణు సహస్ నామాల్లో ఎయిటీ సిక్స్ నుంచి వన్ నాట్ ఎయిట్ వరకు నేర్చుకుందాము సువర్ణ బిందు రక్షోభ్య సర్వవాగీశ్వరీశ్వరహాం మహారథో మహాగట్టో మహాభూతో మహానిధి కుముద కుందర కుంద పావనో నిలహాం अमृताशोऽमृतवपुस्सर्वज्ञः सर्वतोमुखः सुलभसुव्रतसिद्धश्चत्रुजिचत्रुतापणः निग्रधोदुम्बरोष्वत्थश्चानूरान्ध्रनिषूदनः सहस्राचिस्सप्तजिह्वैः सप्तैधसप्तवाहनः अमूर्तिरन् गोचिन्त्य भयकृद्भयनाशनः अनिर्बृहत्कृशस्थूलो गुणभृनिर्गुणो महाधृतस्वधृतस्वास्य प्राग्वंशोभंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुद्धरो धनुर्वेदो दन्दो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकर्मपरायणः अभिप्रायप्रियाप्रीतिवर्धनः विहाय सगति ज्योतिसुरुचिर्हुत भुग्विभुः रविर्विलोचनसूर्य सवितारविलोचनः अनन्तो हुत भुग्भोक्ता सुखजो नैकजोऽग्रजाम् अनिर्विन्न सदाम श्रीलोकाधिष्ठानमद्भुतां सनात्सनातनमः कपिलः कपिरव्ययां स्वस्ति दस्वस्ति कृस्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः आरुद्रः कुण्डलीचक्रीविक्रमूर्जितशासनः शब्दातिकशब्दसः शिशिरशर्वरीकरहम् अक्रूर दक्षो दक्षिणः क्षमिनांरः विद्वत्तमो वीतभयपुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो सुविरो रुचिराङ्गदः जननो जन जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पासप्रजागरः उध्वगस्तत्पथाचारप्राणदप्रणव पनः लयप्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्मृत्युजरातिगहा भूर्भुवस्वस्थरुस्तारसविता प्रपितामहः यज्ञो यज्ञपतिर् यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत यज्ञकृत् यज्ञभृत यज्ञसाधनः यज्ञान्तकृज्ञगुह्यमन्नमन्नादैव चाम् आत्मयो निःस्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टाक्षितिशप्पापनाशनः शङ्खबृन्नन्दकीचक्रीशार्गधन्वागदाधरः रथाङ्गपानिरक्ष्योभ्यः श्री सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमालिकादेशार्गे शङ्खे चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोभिरक्षतु वनमालिकदेशार्गे शङ्खे चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोभिरक्षतु वनमालिकदेशार्गे शङ्खे चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोभिरक्षतु नम इति